ओम स्वस्ति न इंद्रो बृहस्पतिः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम पयः पृथ्व्यां पय ओषधिषु पयो दिव्यन्तरिक्षे पयोदाः पयः स्वतिः प्रदिशः सन्तु मह्यम्। ओम विष्णोरराटमसि विष्णोः श्रुत्रेष्ठो विष्णोः सुरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विश्ववेत्त्वा। ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता यक्षा देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवेन्द्रेन्दो देवता वरुणो देवता। ओम चत्वारि शृंगा त्रयो अस्य पादा द्वे शेरेके सप्त हस्तासो अस्य त्रिदाब्द्यो वृषभो रोररीतीति महादेवो मर्याम् अविवेश। नमः शंभचाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय अदितिर्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमतिर्जनित्वं दीर्घायुत्वाय बलाय वत्सवे प्रजास्वाय सुहस्मा अथो जीव शरदा शतम्। ओम द्वं शान्तरिक्षं धूम शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम शान्तिः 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 सुशान्तिर्भवतु सर्वशान्तिर्भवतु श्रीरस्तु कल्याणमस्तु शुभं भवतु सर्वदा। ओम शान्तिः।